यप्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ना ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनीं अम्ब अनुसन्दधामि गीतेषिनी हर ओं श्रीकृष्ण पह्मणे नम श्रीमद्भगवद्गीता अत पंचमोध्या कर्म सन्यास योग अर्जुन उवाच सन्यास कर्मणां कृष्ण पुनर्योगं च संशसि यत् श्रेय ये एतयोरेकं तन्मे ब्रूहिषु निश्चितम् श्रीभगवानुवाच संन्यासः कर्मयोगौ च निः श्रेयसकराबुभौ तयोस्तु कर्मसंन्यासात् कर्मयोगो विशिष्यते बालाः प्रवदन्ति न पण्डिताः एकमप्यास्तिता सम्यक् वयोर्विन्द्यते फलम् यत्साङ्ख्यं प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति महाबाहो दुःखमाप्तु मयो योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मजितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यतेव किञ्चित् करोमीति युक्तो मन्ये पश्यन् शृण्वन् स्पृशन् शीघ्रन् गच्छन् स्वपक्ष्वसरपन्विषु जन् गृह्णन् उन्मिषन्निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा विनमनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण स्ते सुखं नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् ऋत्वं न लो कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते तत्ते कस्यचित् पापम् न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तत् ज्ञानम् येषां नाशितमात्मनः तेषा आदित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विनयसंपन्ने, ब्राह्मणे गविहस्तिनी, शुनि चैव स्वपाके च पण्डिता समदर्शिनः एव तैर्जितः सर्गा साम्ये मनः निर्दोषं हि समं ब्रह्म तस्माद्ब्राह्मणि ते स्थिताः प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद्ब्रह्मणि स्थितः बाह्यस्पर्शेष्व विन्द्यत्यात्मनि यः सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोग दुःखयो नय एव ते आद्यन्तवन्तः कौन्तेया न तेषु रमते बुधः वयः सोढुं कामक्रोधोद्भवं वेगम् सुखी नरः रामः तथा स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति भन्ते ब्रह्मनिर्वाणं ऋषयक्षीणकल्मषाः चिन्नद्वैधायतात्मानस् सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणौ वर्तते विदितात्मनाम् कृत्वा बहिर्बाह्यां चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा भ्यन्तरचारिणौ यतेन्द्रिया मनो बुद्धिर्मुनिर्मोक्षापरायणः विगते चायतक्रोधो यः सदा मुक्तिरेव सः हरि ओम् भोक्तारम् यज्ञतपसां सर्वलोकमहेश्वरम्